श्रीगुरुभ्यो नमः। हरिः ओम्। सिन्दूरारुणविग्रहाम् त्रिनयनाम् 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 सिन्दूरारुणविग्रहान् त्रिनयनाम् सिन्दूरारुणविग्रहान् त्रिनयनाम् सिन्दूरारुणविग्रहान् त्रिनयनाम् माणिक्य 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 मौळिस्फुरत् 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 माणिक्यमौळिस्फुरत् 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 सिन्दूरारुणविग्रहान् त्रिनयनाम् माणिक्यमौळिस्फुरत् सिन्दूरारुणविग्रहान् त्रिनयनाम् माणिक्यमौळिस्फुरत् सिन्दूरारुणविग्रहान् त्रिनयनाम् माणिक्यमौळिस्फुरत् तारानायक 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 शेखराम् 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 तारानायक शेखराम् तारानायक शेखराम् तारानायक शेखराम् स्मितमुखीं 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 आपीनवक्षोरुहाम् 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 स्मितमुखीमापीनवक्षोरुहाम् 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 तारानायक शेखराम् स्मितमुखीम् आपीनवक्षोरुहाम् तारानायक शेखराम् स्मितमुखीम् आपीनवक्षोरुहाम् तारानायक शेखराम् स्मितमुखीम् आपीनवक्षोरुहाम् पाणिभ्याम् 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 अलिपूर्णरत्नचषकम् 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 पाणिभ्यामलिपूर्णरत्नचषकम् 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 रक्तोत्पलम् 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 बिभ्रतीं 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 रक्तोत्पलम् बिभ्रतीं रक्तोत्पलम् बिभ्रतीं रक्तोत्पलम् बिभ्रतीं पाणिभ्यामलिपूर्णरत्नचषकम् रक्तोत्पलम् बिभ्रतीं पाणिभ्यामलिपूर्णरत्नचषकम् रक्तोत्पलम् बिभ्रतीं
पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीम् पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीम् सौम्यां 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 रत्नघटस्थ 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 सौम्यां रत्नघटस्थ सौम्यां रत्नघटस्थ सौम्यां रत्नघटस्थ रक्तचरणां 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 ध्यायेत् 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 रक्तचरणां ध्यायेत् रक्तचरणां ध्यायेत् रक्तचरणां ध्यायेत् परां परां पराम् अम्बिकाम् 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 परामम्बिकाम् परामम्बिकाम् पराम् अम्बिकाम् सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् पराम् अम्बिकाम् सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम् सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम् सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम्।